नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदिशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परमादरणीयानां विश्वनाथ स्वरूपाणां अस्मद्विद्यागुरूणां चरणारविन्दयोः साष्टांगं प्रणिपत्य अशेष लोकहितंकराणां पूज्यानां स्वामी चरणानां पादपद्मयोश्च सश्रद्धं प्रणिपत्य अद्यतनं व्याख्यानम् आरभ्यते। ह्यस्तने व्याख्याने प्रत्ययान्त तदादि पर्युदासस्य प्रयोजनम् अस्माभिः अधिगतम्। इदानीं प्रत्यय पर्युदासस्य धातु पर्युदासस्य अथ च अर्थवत् पदस्य किमस्ति प्रयोजनम् इति अवगन्तव्यं वर्तते। किमर्थं प्रयोजनम् अवगन्तव्यमस्ति? यतोहि शब्दस्वरूपे अधातुः अप्रत्ययः अप्रत्ययान्तः अर्थवत् इति चत्वारि विशेषणानि आसन्। विशेषणं नाम इतर व्यावर्तकम्। अतः प्रत्येकं विशेषणस्य इतर व्यावर्त्यं किमस्ति इति जिज्ञासा समुदेत्येव। अतः प्रतिपीत्सूनां जिज्ञासा शान्त्यर्थम् आवश्यं प्रयोजनं वक्तव्यम् इति कृत्वा प्रत्ययान्त तदादि पर्युदासस्य प्रयोजनं प्रतिपादितम्। अद्य अर्थवत् पदस्य प्रयोजनं प्रतिपाद्यते। यतोहि यावत् अत्र सूत्रे किन्नाम अर्थवत्वम् इति निरूपणं न भवति तावत् पर्यन्तं प्रत्यय पर्युदासस्य साफल्यं वैफल्यं वा इति निश्चेतुं न शक्यते। अतः प्रत्यय पर्युदासस्य प्रयोजन निरूपणात् प्राक् अर्थवत् पदस्य प्रयोजनम् अर्थवत्वस्य च किं स्वरूपम् इति अवगन्तव्यं भवति। यतोहि भवन्तः पठितवन्तः एव स्युः। नागेश मते प्रत्यय पर्युदासस्य
आवश्यकता न वर्तते। भट्टोजि दीक्षित मते च प्रत्यय पर्युदासस्यापि आवश्यकता अस्ति। अतः येषान्नये प्रत्यय पर्युदासस्य आवश्यकता एव न वर्तते तेषान्नये प्रत्यय पर्युदासस्य प्रयोजनमपि न अपेक्षितम्। तादृशाः आचार्याः सन्ति नागेश भट्टाः। अतः प्रत्यय पर्युदासस्य कथन्न प्रयोजनम् इति ज्ञानाय अर्थवत्व स्वरूपम् अस्माभिः अवगन्तव्यं भवति। अतः अद्य अर्थवत् शब्दस्य सिद्धि प्रकारः, अर्थवत् पदस्य प्रयोजनं, तदग्रे अर्थवत्वस्य स्वरूपम् इति क्रमेण प्रतिपादयिष्यामि। अत्र अर्थः अस्यास्तीति अर्थवत् तदस्यास्त्यस्मिन्निति मतु इति सूत्रेण अर्थ शब्दात् संसर्गे अर्थे मतु प्रत्ययः। संसर्गः इत्युक्ते संबंधः। यतोहि भूमनिन्दा प्रशंसासु नित्ययोगे तिशायने संसर्गेस्ति विवक्षायां भवन्ति मतुवादयः इति श्लोकवार्तिकं वर्तते। अस्मिन् च वार्तिके मतुवादयः प्रत्ययाः केषु केषु अर्थेषु भवन्ति इति प्रतिपादितम् अस्ति। तर्हि अर्थ शब्दात् मतु प्रत्यये कृते अर्थवत् इति पदं निष्पद्यते। मतुवर्थः संसर्गः। संसर्गे अर्थे मतु प्रत्ययस्य जायमानत्वात्। एवंच अर्थ शब्दोपि अनेकार्थकः दृष्टः। रयि वस्तु प्रयोजन निवृत्तिषु, रयि वस्तु प्रयोजन निवृत्तिषु अविधेय रयि वस्तु प्रयोजन निवृत्ति, अर्थोभिधेय रयि वस्तु प्रयोजन निवृत्तिषु इति कोशवचनं वर्तते। अर्थः अविधेय रयि वस्तु प्रयोजन निवृत्तिषु एतेषु पंचषु अर्थेषु अर्थ शब्दः वर्तते। अविधेयः इत्युक्ते वाच्यः, रयि इत्युक्ते धनं, वस्तु प्रयोजन निवृत्ति। एतेषु पंचषु अर्थेषु अर्थ शब्दः वर्तते। तर्हि किमर्थको अत्र अर्थ शब्दः? यस्मात् अर्थ शब्दात् मतु प्रत्ययः जातः स अर्थ शब्दः कस्य अर्थस्य वाचकः वर्तते इति सामान्यतः प्रश्नः। तर्हि अर्थ शब्दः अविधेयार्थक एव अस्ति, न तु धनार्थकः, वस्त्वर्थकः, प्रयोजनार्थकः, निवृत्त्यर्थको वा अत्र अर्थ शब्दः विवक्षितः। अपितु अर्थ शब्दः अविधेयार्थकः अत्र अस्ति। एवंच अर्थः अस्य अस्ति इति अर्थवत्। अर्थः इत्युक्ते अविधेयः, अस्य अस्ति इति अर्थवत्। तर्हि अर्थस्य
अविधेयस्य अर्थस्य संबंधः शब्देन साकं कीदृशः संबंधः भवति? यतोहि अत्र यः षष्ठ्यर्थः वर्तते स अर्थ शब्दस्वरूपमिति, यतोहि अर्थवत् इदं शब्दस्वरूपे विशेषणं वर्तते। तर्हि अर्थवत् इत्यस्य अर्थः वाच्य संबंधः, तर्हि अविधेय संबंधः, अविधेय संबंधः शब्दस्य कः संभवति? तर्हि वृत्तिमत्व रूपः एव संबंधः अर्थस्य शब्देन सह संभवति। अर्थः अस्यास्तीति अर्थवत्, मतुवर्थः संसर्गः, तर्हि अर्थस्य शब्देन सह कः संसर्गः? तर्हि वृत्तिमत्व रूपः संसर्गः। वृत्तिश्च त्रिधा, शक्ति लक्षणा व्यंजना च। एवं शक्त्या अर्थ प्रतिपादकं शब्दस्वरूपं प्रातिपदिकं भवति, लक्षणया अर्थ प्रतिपादकं शब्दस्वरूपं प्रातिपदिकं भवति, व्यंजनया वा अर्थ प्रतिपादकं शब्दस्वरूपं प्रातिपदिकं भवति। अर्थात यत् शब्दस्वरूपं वृत्तिमद् भवति तत् प्रातिपदिकं भवति। अतः अर्थवत् शब्दस्य व्युत्पत्तिलभ्यः अर्थः वर्तते वृत्तिमत्वम् अर्थवत्वमिति। अधुना अर्थ शब्देन यदा अविधेय रूपः अर्थः गृहीतः तदा एव अर्थवत् पदेन वृत्तिमत्व रूपस्य अर्थस्य लाभः। अन्यथा अर्थ शब्दः यदि धनवाची स्यात् तर्हि अर्थः इत्युक्ते धनम्, अस्य अस्ति इति धनवत्, तर्हि धनम् इत्युक्ते द्रव्यम्, द्रव्यस्य द्रव्यांतरेण सह कदाचित् संयोग संबंधोपि भवितुमर्हति। अतः वृत्ति अर्थ धनवाचक अर्थ शब्दस्य अत्र ग्रहणे वृत्तिमत्व रूप अर्थवत्वस्य लाभः न संभवति। उच्यते न संभवति चेत् न हानि का वर्तते? तर्हि उच्यते यत् तादृश अर्थवत्वं शब्दस्वरूपे अत्र अभिप्रेतं न वर्तते, अपितु वृत्तिमत्व रूपमेव अर्थवत्वं शब्दस्वरूपे अभिप्रेतम् अस्ति। कथं? तर्हि उच्यते भगवता पाणिनिना प्रत्यय पर्युदासः इह सूत्रे कृतो वर्तते, धातु पर्युदासः कृतः वर्तते। तर्हि प्रत्यय पर्युदासः किमर्थं कृतः? प्रत्ययस्य प्रातिपदिक संज्ञा वारणाय प्रत्यय पर्युदासः कृतो वर्तते। अधुना प्रत्यय पर्युदासा भावे प्रत्यये अर्थवत्वं वक्तव्यं खलु। तर्हि प्रत्यये कीदृशम् अर्थवत्वं संभवति? वृत्तिमत्व रूपमेव अर्थवत्वं संभवति। अन्यत् अर्थवत्वं प्रत्यये धातौ वा न संभवति। यतोहि प्रत्ययाः तत्तदर्थ बोधकाः वर्तन्ते, तत्तद अर्थे प्रत्ययानां व्याकरण शास्त्रे अनुशासनं कृतं वर्तते। अतः प्रत्ययाः अर्थान् बोधयन्ति इति कृत्वा प्रत्यये
धातौ च वृत्तिमत्व रूपम अर्थवत्वम वर्तते, अतः प्रत्यय पर्युदासा भावे वृत्तिमत्व रूप अर्थवत्वस्य प्रत्ययेपि सत्वात् तस्य प्रातिपदिक संज्ञा स्यात्। तद् वारणार्थमेव भगवता पाणिनिना प्रत्यय पर्युदासः कृतः वर्तते। इदानीं निष्कर्षः कः जातः यत् अर्थवत् सूत्रे वृत्तिमत्व रूपम अर्थवत्वं स्वीकृतं, तत्र प्रमाणं वर्तते प्रत्यय पर्युदासः, धातु पर्युदासः। अयं प्रत्यय पर्युदास एव बोधयति यत् अर्थवत् शब्देन वृत्तिमत्व रूपस्य अर्थस्य बोधः भगवतः पाणिनेः अभिष्टो वर्तते। अतः अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे वृत्तिमत्व रूपम अर्थवत्वं भट्टोजिदीक्षितानामपि विवक्षितं वर्तते प्रत्यय पर्युदासात्। अधुना अस्तु, वृत्तिमत्व रूपम अर्थवत्वम अर्थवत् शब्देन विवक्षितम् अस्तु। अधुना आशंका वर्तते यत् अर्थ शब्दात् इनि प्रत्ययः किमर्थं न भवति, यथा अर्थी, अर्थः अस्यास्ति इति अर्थी। इनि प्रत्यय विधायकं वार्तिकं वर्तते अर्थाच्च सन्निहिते, तत्रैव तदन्ताच्चेति इत्यपि वार्तिकं वर्तते। एवंच अर्थ शब्दात् अर्थान्त शब्दाच्च इनि प्रत्ययः भवति, यथा अर्थी, विद्यार्थी, ज्ञानार्थी, धनार्थी इत्यादौ इनि प्रत्ययः तदन्ताच्चेति वक्तव्यम् इति वार्तिकेन। अर्थी इत्यत्र तु अर्थाच्च सन्निहिते इत्यनेन इनि प्रत्ययः। तर्हि अत्रापि अर्थः अस्यास्ति इति विग्रहे अर्थ शब्दात् इनि प्रत्ययः कुतो न जातः। तर्हि उच्यते इनि प्रत्यय विधायकं सूत्रं वर्तते, शास्त्रं वर्तते अर्थाच्च सन्निहिते, एवंच असन्निहिते अर्थे विद्यमानात् अर्थ शब्दात् इनि प्रत्ययः भवति इति तस्य शास्त्रस्य अर्थः। वाच्यवाचक भाव संबंधेन असन्निहिते अर्थे विद्यमानात् अर्थ शब्दात् इनि प्रत्ययः भवति इति तस्य शास्त्रस्य अर्थः। अधुना अर्थी इत्युच्यमाने अर्थ शब्दः धनवाचक अर्थ शब्दात् प्रयोजनवाचक अर्थ शब्दात् वा यदि इनि प्रत्ययः स्वीक्रियते, तदा स एव मनुष्यः धनं कामयते यस्य मनुष्यस्य धनम् असन्निहितं भवति। यस्य धनं सन्निहितं स मनुष्यः धनं न कामयते, यस्य असन्निहितं धनमस्ति स एव मनुष्यः धनं कामयते। यस्य इष्टं न सिद्धं स एव पुरुषः तद् वस्तु इच्छति। यस्य तु यद् सिद्धं वर्तते तद् विषयिणी इच्छापि न भवति, यतोहि इच्छा सर्वदा असिद्ध विषयणी एव भवति, सिद्ध विषयणी इच्छा न भवति। यथा
भवद्भिः जलं पीतं वर्तते, अतः जलपानं सिद्धमस्ति। अतः जलपान विषयकेच्छा न जायते। ओदनं न भुक्तम्, अतः ओदन भोजनम् असिद्धमस्ति। तस्मात् तद विषयणी इच्छापि जायते। तर्हि इच्छा सर्वदा असिद्ध विषयणी एव भवति। तर्हि अस्य असन्निहित इत्यनेन अयमेव अर्थः बोध्यते यत् यस्य यद् असन्निहितं भवति स तदेव वस्तु कामयते। यस्य तु यत् सन्निहितं प्राप्तं भवति तद्वस्तु न कामयते, तद्वस्तु न नेच्छति इत्यर्थः। इच्छायाः असिद्ध विषयकत्वात्। एवंच अत्र अविधेयवाचक अर्थ शब्दात् अर्थाच्चासन्निहिते इति सूत्रेण इनि प्रत्ययः वक्तुं न शक्यते, यतोहि शब्दार्थयोः तादात्म्य संबंधस्य स्वीकारात् शब्दार्थयोः नित्य संबंधस्य स्वीकारात् शब्दात् अर्थः न कदापि असन्निहितो भवति। अर्थात् शब्दोपि न कदाचित् असन्निहितः। शब्दार्थयोः नित्य संबंधस्य सत्वात् तादात्म्य संबंधस्य च सत्वात्। तदुक्तं पस्पसायां नित्ये शब्दार्थ संबंधे इति वार्तिकेन शब्दस्य अर्थस्य शब्दार्थ संबंधस्य च नित्यता वार्तिकृद्भिः उक्ता वर्तते। वाक्यपदीयेपि नित्याः शब्दार्थ संबंधाः समाम्नाता महर्षिभिः सूत्राणां सानुतंत्राणां भाष्याणां च प्रणेत्रिभिः। सूत्राणां सानुतंत्राणां इत्युक्ते वार्तिकाराणां, भाष्याणां च भाष्यकाराणां शब्दार्थयोः यह संबंधः स नित्यः इति अभिप्रेतः वर्तते। अतः शब्दार्थ संबंधस्य नित्यत्वात् अर्थ शब्दाभिधेयः अर्थः कदाचिदपि असन्निहितः न भवति। अर्थः अतः अर्थस्य असन्निहितत्वाभावात् अर्थाच्चासन्निहिते इति वार्तिकेन शास्त्रेण इनि प्रत्ययः भवितुं नार्हति। अतएव मतु प्रत्ययेन निर्देशः कृतः। किंच भाष्येपि असन्निहित इति किमर्थम्? तर्हि प्रत्युदाहरणं प्रदत्तम् अर्थवान् इति। यदा अर्थः सन्निहितः अस्ति, अर्थ इत्युक्ते गौः, धनं, यदा यस्य गौः सन्निहिता वर्तते स अर्थवान् इति कथ्यते। यस्य गौः सन्निहिता नास्ति स अर्थी इति कथ्यते। एवंच यस्य यद्वस्तु सन्निहितम् अस्ति, अर्थ इत्युक्ते धनं, तर्हि धनम् इत्युक्ते यस्य पार्श्वे भवनानि वर्तन्ते, यस्य पार्श्वे गावः सन्ति, यस्य पार्श्वे द्रव्याणि वर्तन्ते, हिरण्यमस्ति, रजतमस्ति, स तस्य हिरण्यादिकं सन्निहितमस्ति। अतः तदा स अर्थी न भवति, अपितु अर्थवान् भवति।
अतः अत्र अभिधेयः अर्थः सन्निहित एव भवति। अतः अत्र इनि प्रत्ययस्य प्राप्तिः न वर्तते, अपितु मतु प्रत्यय एव भवति। अतएव अर्थवत् इत्यत्र मतु प्रत्ययेन निर्देशः भगवता पाणिनिना कृतो वर्तते। अधुना अस्य अर्थवत्व विशेषणस्य किमस्ति प्रयोजनम्? यतोहि शब्दस्वरूपे अर्थवत्व विशेषणं दत्तं वर्तते। संभव व्यभिचाराभ्यां विशेषणं स्यादर्थवत् इति अभियुक्त वचन प्रामाण्यात् व्यभिचार बारकस्यैव विशेषणस्य सार्थक्यं व्यभिचारा बारकस्य विशेषणस्य सार्थक्यं न भवति। इदानीं शब्दस्वरूपे यत् अर्थवत्व विशेषणं दत्तं तत् व्यभिचारा बारकत्वात् असंगतम् इति पूर्वपक्षी वदति। कथम्? अधुना राम इत्यादि शब्दानां प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। अधुना अर्थवत्व विशेषणं शब्दस्वरूपे न दीयते, अर्थात अर्थवत् पदस्य ग्रहणम् अर्थवत् इति सूत्रे न क्रियते। तदा सूत्रस्वरूपं भवति अधातुर प्रत्ययः प्रातिपदिकम्। तस्य अर्थः धातु भिन्नं प्रत्यय भिन्नं प्रत्ययान्त तदादि भिन्नं शब्दस्वरूपं प्रातिपदिकं भवति। एवञ्च अवित्पन्नानां राम इत्यादि शब्दानां धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् प्रत्ययान्त तदादि भिन्नत्वात् च प्रातिपदिक संज्ञा सिद्धा। अतः शब्दस्वरूपे अर्थवत्व विशेषणानुपादानेपि राम इत्यादि लक्ष्यानां सर्वेषां प्रातिपदिक संज्ञायाः सिद्धत्वात् प्रातिपदिक संज्ञा विधानार्थं शब्दस्वरूपे अर्थवत्व विशेषणं नापेक्षितम्। तस्मात् अर्थवत्व विशेषणं व्यर्थमेव इति पूर्वपक्षे आशंकते। तस्य समाधानं सिद्धान्ती वदति। प्रायः अयं विचारः भवद्भिः अवगतः स्यात्। तथापि तदा सिद्धान्ती वदति यत् यदि शब्दस्वरूपे अर्थवत्व विशेषणं न दीयते तथा सति धनं वनम इत्यादौ प्रतिवर्णं प्रातिपदिक संज्ञा स्यात्। सत्यां हि प्रातिपदिक संज्ञायां सुबुत्पत्तिश्च स्यात् तद्वारणाय अर्थवद् इति विशेषणं दातव्यम्। दत्ते च विशेषणे समुदायो हि अर्थवान् तस्य एकदेशो अनर्थकः इति नियमेन ध अ न अ म इति वर्ण समुदाय एव अर्थवान् वर्तते। तस्य एकदेशः प्रत्येकम् अवयवः अनर्थकः अस्ति। अतः अनर्थकत्वात् धनं वनम् इत्यादौ प्रत्येकं वर्णानां प्रातिपदिक संज्ञा न भवति। यदा अर्थवद् विशेषणं शब्दस्वरूपे न स्यात् तदा धनं वनम् इत्यादौ प्रत्येकं वर्णस्य अनर्थकत्वेपि प्रातिपदिक संज्ञा स्यात्। एवञ्च प्रातिपदिक संज्ञा निबन्धना सुबुत्पत्तिश्च स्यात् तद्वारणाय अर्थवद् इति विशेषणं दातव्यम् इति सिद्धान्तिना उच्यते। तदुपरि पूर्वपक्षी कथयति यत् अत्र धनं वनम् इत्यादौ प्रत्येकं वर्णानां प्रातिपदिक संज्ञायाः
प्रयोजनं न वर्तते। यतोहि प्रातिपदिक संज्ञायां जातायां स्वाद्युत्पत्तिः भवद्भिः वक्तुं न शक्यते। कथं? यतोहि हुम फट इत्यादि शब्देभ्यः लिंग संख्यादेः प्रतीत्यभावेपि स्वाद्युत्पत्तिः भवति। तत्र गमकं वर्तते अव्ययादाप् सुपः इति सूत्रम्। अत्र धनं वनम् इत्यादौ प्रत्येकं वर्णेभ्यः स्वाद्युत्पत्त्यर्थं किञ्चित् गमकं न वर्तते। अतः गमकाभावात् एकवचनम् उत्सर्गतः करिष्यते इति वचनस्य अप्राप्तत्वात् प्रत्येकं वर्णेभ्यः स्वादुत्पत्तिः भवितुं नार्हति। अतः फलाभावात् प्रातिपदिक संज्ञापि न भविष्यति इत्येकम्। द्वितीयञ्च यत् धनं वनम् अधुना अर्थवद् इति पदं नास्ति, तदा धनं वनम् इत्यादौ प्रत्येकं वर्णस्यापि प्रातिपदिक संज्ञा प्राप्ता, अथ च समुदायस्यापि प्रातिपदिक संज्ञा प्राप्ता। अर्थवद् इति पदं न वर्तते चेत् अनर्थकस्य अथ च अर्थवतः उभयस्यापि प्रातिपदिक संज्ञा भवति। ध अ न अ इति प्रत्येकम् अवयवः अनर्थकः, किन्तु समुदायस्तु अर्थवान् वर्तते। एवञ्च अर्थवद् इति पदस्य अभावे अनर्थकस्य ध अ न अ इति प्रत्येकं वर्णस्यापि प्रातिपदिक संज्ञा प्राप्ता, तथा च समुदायस्यापि प्रातिपदिक संज्ञा प्राप्ता। तर्हि अस्य अत्र कस्य प्रातिपदिक संज्ञा स्यात्? तर्हि उच्यते यत् यदि अवयवस्य समुदायस्य च प्रातिपदिक संज्ञा उच्यते, तदा अवयवस्य प्रातिपदिक संज्ञा अंतरंगा वर्तते। प्रथमोपस्थिति निमित्तकत्वम् अंतरंगत्वम्, विलंबोपस्थिति निमित्तकत्वम् बहिरंगत्वम्। तर्हि समुदायावयवयोर्मध्ये कस्य प्रथमोपस्थितिः भवति? अवयवस्य। पश्यन्तु, धन अत्र ध अ न अ इति चत्वारः वर्णाः वर्तन्ते, चतुर्णां वर्णानां समुदायः। तर्हि समुदायस्य उपस्थितिः विलम्बेन भविष्यति। समुदायोपस्थित्यपेक्षया अवयवानाम् उपस्थितिः स्वल्पेन कालेन शीघ्रतया भविष्यति। कथं? भवद्भिः स्मृतं स्यात् यत् भाष्यकारैः गौः इत्यत्र यावत् वाग् गकारे वर्तते न तावत् औकारे इत्युक्तम्। इत्युक्ते गौः इत्युच्यमाने प्रथमं गकारस्य उच्चारणं भवति। यदा गकारोच्चारणं भवति तदनन्तरम् एव औकारस्य। तर्हि अत्रापि धनं वनम् इत्यत्र प्रथमतया धकारस्य उच्चारणं भविष्यति, तदनन्तरम् अकारस्य, तदनन्तरं नकारस्य, तदनन्तरम् अकारस्य। तर्हि चतुर्णां वर्णानाम् उच्चारणानन्तरं समुदायस्योपलब्धिः भवति। समुदायोपलब्धेः
प्राक् अवयवानाम् उपलब्धिः भवति, यतो हि समुदायं प्रति अवयवस्य कारणत्वं वर्तते। अधुना समुदायापेक्षया अवयवस्य प्रथमोपस्थितिः इत्यत्र वैयाकरणरीत्या भाष्यं प्रमाणं दर्शितम्। यावत् वाग् गकारे गौः इत्यत्र यावत् वाग् गकारे वर्तते न तावद् औकारे। गौः इत्यत्र गकारोच्चारणानन्तरमेव औकारस्योच्चारणम्। तर्हि गकारोच्चारणापेक्षया औकारोच्चारणापेक्षया गकारोच्चारणम् अंतरंगमस्ति। गौ अर्थात ग औ इति समुदायापेक्षया गकारस्य औकारस्य च उपस्थितिः अंतरंगा अस्ति। न्यायनये च समुदायं प्रति अवयवस्य कारणत्वम्। तर्हि कारणं नाम कार्यनियत पूर्ववृत्तित्वम्। तर्हि कार्यनियत पूर्ववृत्तित्वम् अवयवानां वक्तव्यम्। तर्हि अवयवस्य प्रथमोपस्थितिः अस्ति, शीघ्रतया उपस्थितिः वर्तते, अन्यथा कार्यकारण भाव एव न स्यात्। अत्र इष्यते च कार्यकारण भावः। तस्मात् अवयवानाम् उपस्थितिः अंतरंगा। तर्हि अंतरंगत्वात् धनं वनम् इत्यत्र प्रत्येकम् अवयवानां प्रातिपदिक संज्ञा भविष्यति। प्रातिपदिक निबंधना स्वादित्पत्तिश्च भविष्यति। एवंच ध सु अ सु न सु अ सु इति जाते। अधुना समुदायस्य ध सु अ सु न सु अ सु इति समुदायस्यापि प्रातिपदिक संज्ञा प्राप्नोति। तर्हि समुदायस्यापि प्रातिपदिक संज्ञा स्यात्। तथा च प्रातिपदिकं भवति ध अ ध सु अ सु न सु अ सु। प्रातिपदिकावयवः सु भवति धकारोत्तरवर्तीषु अकारोत्तरवर्तीषु नकारोत्तरवर्तीषु अकारोत्तरवर्तीषु। अतः प्रातिपदिकावयवत्वात् सुपः लुग् भविष्यति। एवंच धनं वनम् इत्यादौ प्रत्येकं वर्णानां प्रातिपदिक संज्ञायाः सत्वेपि सुपः श्रवणापत्ति रूपः दोषः न वर्तते। तस्मात् फलाभावात् प्रातिपदिक संज्ञा एव न भविष्यति इति एकम्। द्वितीयं पूर्वपक्षी द्वितीयं हेतुं वदति यत् धनं वनम् इत्यत्र प्रत्येकम् अवयवस्यापि प्रातिपदिक संज्ञा प्राप्ता, अथ च समुदायस्यापि प्रातिपदिक संज्ञा प्राप्ता। तर्हि वृक्ष प्रचलन न्यायेन एकाच दुर्वचन न्यायेन वा समुदायस्यैव प्रातिपदिक संज्ञा भविष्यति, न तु प्रत्येकम् अवयवस्य। यथा भूधातोः लिटि लिटि धातोरनभ्या भूधातोः लिटि लिटः स्थाने तिवादेशे तस्य स्थाने प्रस्मैपदानां णलतुस् स्थलथुस् अणलवमाः इति सूत्रेण णलादेशे अनुबंध लोपे भुवो भुग्लुङ् लिटो इति सूत्रेण भुगागमे कृते भुव अ इति जाते। स्थानिवद् भावेन अणलादेशे लिट्त्वम् आदाय लिटि धातुरनभ्यासस्य इति सूत्रेण इदानीं द्वित्वं वक्तव्यं वर्तते। अनभ्यास धात्वव्यवस्य एकाचः। तर्हि अत्र भू इति प्रथमः एकाचः, भुव इति द्वितीयः एकाचः, उब इति तृतीयः एकाचः।
तर्हि अनभ्यास धात्ववयवाः त्रयः एकाचः अत्र संभवन्ति। तर्हि कस्य एकाचः अत्र द्वित्वं कर्तव्यम्? तर्हि तत्र समाधानं संप्रदाये उच्यते यत् भूव इति एकाचः एव द्वित्वम्। कथम्? अधुना उब इति एकाचः द्वित्वं विधीयते अथवा भू इति एकाचः द्वित्वं विधीयते, तदा उब इत्यस्य द्वित्वं प्राप्तमस्ति लिटि धातुरनभ्यासस्य इति शास्त्रेण। अधुना भू इत्यस्य द्वित्वं स्यात्, किन्तु यथा भू इति अनभ्यास धात्वव्यव एकाच वर्तते, तद्वत् उब इत्यपि अनभ्यास धात्वव्यव एकाच अस्ति। तर्हि भूव इत्यस्य द्वित्वं यदि न क्रियते, भू इत्यस्य उव इत्यस्य वा द्वित्वं क्रियते, तदा भूव इत्यस्य यदा द्वित्वं तदा उव इत्यस्यापि द्वित्वस्य प्राप्तिः अस्ति। तद्द्वित्वं बाधनीयं स्यात्। अर्थात उब इत्यस्य द्वित्वकरणार्थं लिटि धातोरनभ्यासस्य इति सूत्रं न प्रवर्तते इति वक्तव्यं भवति। एवञ्च यत्र अवयवस्य समुदायस्य च कार्यं विधीयते, तत्र अवयवानां कार्यसम्पादने सति समुदायस्य कार्याभावबोधने सति कस्यचित् एकस्य अवयवस्य कार्यं जातं चेत् अपरस्यापि अवयवस्य कार्यं प्राप्तं, तत् कार्यं न भवति इति कल्पनीयं। तदा शास्त्रस्य बाधः कल्पनीयः भवति। अतः अवयवानां समुदायस्य च कार्ये प्राप्ते समुदायस्यैव कार्यं भवति। यदा समुदायस्य कार्यं भवति चेत् तत्कार्यम् अवयवाः अपि लभन्ते वृक्ष प्रचलन न्यायेन। यथा वृक्षकम्पने सति वृक्षाणाम् अवयवभूतानि पत्राणि अपि कंपितानि भवन्ति। तद्वत् समुदाये भूव इति समुदाये दुरुच्यमाने तद् अवयवाः अपि दुरुक्ताः भवन्ति। अतः एकाच दुर्वचन न्यायेन यत्र अवयवस्य समुदायस्य वा कार्यं प्राप्तं तत्र समुदायस्यैव कार्यं भवति इति वैयाकरण सरणिः। तर्हि अत्र समुदायस्यापि कार्यं प्राप्तं अवयवस्यापि कार्यं प्राप्तं, तर्हि समुदायस्यैव प्रातिपदिक संज्ञा रूपं कार्यं भविष्यति, प्रत्येकम् अवयवस्य कार्यं न भविष्यति। अतः प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञायाः प्राप्ति एव प्रातिपदिक संज्ञायाः वारणम् एकाच दुर्वचन न्यायेन कर्तुं शक्यते। तदर्थम् अर्थवत् इति पदस्य उपादानं नावश्यकम् इति पूर्वपक्षी वदति। एकाच दुर्वचन न्यायस्य कः अर्थः महोदय? तत् उक्तं खलु, एकाच दुर्वचन न्याय। अधुना लिटि धातोरनभ्यास एकाच दुर्वचनं न्यायस्य इदम् एव तात्पर्यम्, यत्र समुदायस्य अवयवस्य वा कार्यं प्राप्तं तत्र समुदायस्यैव कार्यं भवति। पश्यन्तु, एकाच दुर्वचन न्याय इत्यस्य अर्थः भूव अ इत्यवस्थायां लिटि धातुरनभ्यासस्य इति सूत्रेण अनभ्यास धात्वव्यवस्य प्रथमस्य एकाचः द्वित्वं विधीयते। विधीयते न वा? तर्हि अत्र अनभ्यास धातुः अस्ति भुव इति, एकदेश विकृतम् अनन्यवत् अथवा यदागम परिभाषया भुव इति धातुः वर्तते। तद
अवयवः एकाच भू उब भुब इति त्रयः एकाचः वर्तन्ते। तर्हि अधुना कस्य एकाचः द्वित्वम्? भू इत्यस्य यदि द्वित्वं क्रियते तदा उब भुब इत्यनयोः अपि द्वित्व प्राप्तिः वर्तते। तस्य इदानीं बाधः कर्तव्यः। लक्ष्ये लक्षणं सकृदेव प्रवर्तते न तु बारंबारं। प्राप्तिः अस्ति। प्राप्तिः इत्युक्ते उद्देश्यतावच्छेदक संबंध सत्वं प्राप्तिः, विधेय संबंध सत्वं प्रवृत्तिः। प्राप्ति प्रवृत्तियोर मध्ये भेदः कस्य? अत्र अस्य शास्त्रस्य प्राप्तिः अस्ति, अस्य शास्त्रस्य प्रवृत्तिः। तर्हि प्राप्ति प्रवृत्तियोर मध्ये भेदः वर्तते। प्राप्तिः इत्युक्ते कस्यचित् शास्त्रस्य प्राप्तिः इत्युक्ते तच्छास्त्रीयोद्देश्यतावच्छेदक संबंध सत्वं प्राप्तिः। तस्य शास्त्रस्य प्रवृत्तिः इत्युक्ते तच्छास्त्रीयोद्देश्यतावच्छेदक विधेय संबंध सत्वं प्रवृत्तिः। यथा पश्यन्तु अत्र दैत्य अरि इत्यवस्थायां आद्गुणः इति शास्त्रस्य प्रवृत्तिः वर्तते, प्राप्तिः वा? प्राप्तिः। प्राप्तिः। तर्हि आद्गुणः इति शास्त्रस्य प्राप्तिर्नाम आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदक संबंध सत्वम्। अधुना आद्गुणः इति शास्त्रस्य उद्देश्यतावच्छेदकं वर्तते अजव्यवहित पूर्वत्व विशिष्ट अवर्णत्वम्। तस्य संबंधः स्वरूप संबंधः। अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अजव्यवहित पूर्वत्व विशिष्टे अवर्णे स्वरूप संबंधेन तिष्ठति। यदि जातिः अस्ति चेत् समवाय संबंधेन, तत्र न आग्रहः। तर्हि आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदकम् अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अजव्यवहित पूर्वत्व विशिष्टावरणत्वं यत्र यत्र भविष्यति तत्र तत्र आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदक संबंधः भविष्यति न वा? भविष्यति। तर्हि दैत्य अरि इत्यत्र अच वर्तते, अरि घटककारः, तदव्यवहित पूर्वत्व विशिष्टावरणत्वं दैत्य घटक यकारोत्तरवर्ती अकारे अस्ति न वा? अस्ति न वा स्वरूप संबंधेन? अस्ति अस्ति। तर्हि आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदक संबंधः दैत्य अरि इत्यत्र वर्तते। अतः आद्गुणः इति शास्त्रस्य अत्र प्राप्तिः। उपेन्द्रः इत्यत्र आद्गुणः इति शास्त्रस्य प्रवृत्तिः। यतो हि प्रवृत्तिर्नाम आद्गुणः इति शास्त्रस्य प्रवृत्तिर्नाम आद्गुणः इति शास्त्रीय विधेय संबंधः। आद्गुणः इति शास्त्रस्य विधेयः वर्तते पाणिनी संकेत संबंधेन गुणपदवान् अकारः एकारः ओकारः। तर्हि विधेयः अकारः एकारः ओकारः एषु अन्यतमः। उपेन्द्रः इत्यत्र एकारः अस्ति न वा? उत्तम जी, तर्हि अस्ति। तर्हि आद्गुणः इति शास्त्रस्य न श्रुतं, वदन्तु उत्तम जी। उपेन्द्रः इत्यत्र एकारः आद्गुणः इति शास्त्रेण विहितः। तर्हि आद्गुणः इति शास्त्रस्य विधेयः भवति अकारः एकारः ओकारः। अत्र प्रकृतस्थले विधेयः एकारः, तत्संबन्धः उपेन्द्रः इत्यत्र वर्तते घटकत्वरूपः संबन्धः, घटितत्वरूपो वा संबन्धः।
अतः आद्गुण इति शास्त्रीय विधेय संबंधः उपेन्द्रः इत्यत्र वर्तते इति कृत्वा आद्गुण इति शास्त्रमत्र प्रवृत्तम् इति उच्यते। तर्हि यदा भू इत्यस्य द्वित्वं क्रियते तदानीं लिटि धातोरणभ्यासस्य इति शास्त्रस्य उब भूब इत्यंसे प्राप्तिः वर्तते। कथं कृत्वा प्राप्तिः? प्राप्ति नाम उद्देश्यतावच्छेदक संबंध सत्वं प्राप्तिः। पश्यन्तु, लिटि धातोरणभ्यासस्य इति शास्त्रस्य एकत्वम् एतेषु त्रिषु वर्तते, अतः प्रवर्तते। तेषां त्रयाणामेव द्वित्वं प्राप्नोति। कुत्र? भू भू एवं उभ। सत्यं सत्यम्। अधुना कथं प्राप्नोति इति तदेव निरूपयामि। अधुना लिटि धातोरनभ्यासस्य इति सूत्रस्य अर्थः अनभ्यास धात्ववयवस्य प्रथमस्य एकाचः द्वित्वम्। तर्हि अनभ्यास धात्ववयव प्रथम एकाचत्वं लिटि धातुरनभ्यासस्य इति सूत्रस्य उद्देश्यतावच्छेदकम्। तत् उद्देश्यतावच्छेदकं यत्र यत्र भविष्यति तत्र तत्र लिटि धातुरनभ्यासस्य इत्यस्य प्राप्तिः। अत्र पश्यन्तु, अनभ्यास धातुः वर्तते भुव धातुः। अनभ्यास धात्ववयव प्रथम एकाच भू उब भुव इति एकाच त्रयम् अत्र लब्धुं शक्यते। तर्हि अनभ्यास धात्ववयव प्रथमैकाचत्वं भू इत्यत्र भवद्भिः स्वीकृतं, तस्य द्वित्वं स्वीकृतं। तर्हि उब इत्यत्र अनभ्यास धात्ववयव प्रथमैकाचत्वम् अस्ति न वा? उत्तम जी, अस्ति अस्ति महोदय। भूब इत्यत्र अस्ति न वा? अस्ति। अतः लिटि धातुरनभ्यासस्य इत्येतत् शास्त्रीयोद्देश्यतावच्छेदकस्य भूब उब इत्यत्रापि सत्वेन तस्यापि द्वित्वं प्राप्तं। तदा द्वित्वं कथं न भवति? तर्हि भवद्भिः समाधानं दातव्यं। लक्ष्ये लक्षणं सकृदेव प्रवर्तते, न तु वारं वारं। तदा द्वित्वस्य प्राप्तिः आसीत्, तस्य बाधः सकृद्गति न्यायेन बाधः भवद्भिः स्वीकृतः। तर्हि यत्र अवयवस्य समुदायस्य च कार्यं प्राप्नोति तत्र समुदायावयवस्य कार्यम् उच्यते चेत् अवयवान्तरस्य कार्यं न प्राप्नोति इति कृत्वा तत्रापि शास्त्रस्य प्राप्तत्वात् तस्य बाधः वक्तव्यः सकृद्गति न्यायेन। तदपेक्षया समुदायस्यैव द्वित्वरूपं कार्यं विधीयताम्। एवञ्च समुदाये दुरुच्यमाने तद अवयवाः अपि दुरुक्ताः भवन्ति। पश्यन्तु, यदा भुव इत्यस्य द्वित्वं यदि कृतं स्यात् तदा कस्य दुरुच्चारणं भवति? भुव इत्यस्य द्वित्वं स्यात् तर्हि कस्य कस्य दुरुच्चारणं भवति? भ इत्यस्य, उ इत्यस्य, ब इत्यस्य। एवञ्च भुव इति समुदायस्य द्वित्वे क्रियमाणे भकारस्य उच्चारणद्वयम्, इत्युक्ते भकारद्वयस्य उच्चारणम्, उकारद्वयस्य उच्चारणं, बकारद्वयस्य उच्चारणम्, अत्रैव पर्यवसानं भवति खलु। यदि प्रत्येकम् एकाचः द्वित्वं क्रियते तदापि भकारद्वयस्य उच्चारणम्, उकारद्वयस्य उच्चारणं, बकारद्वयस्य उच्चारणम्। एवञ्च समुदाये दुरुच्यमाने प्रत्येकम् अवयवाः अपि दुरुक्ताः भवन्ति। अतः एकाच दुर्वचन न्यायेन समुदायस्यैव द्वित्वं विधीयते इति तत्रत्यः शरणिः। अत्र प्रकृत अवगतम् एकाच दुर्वचन न्यायः।
प्रकृतस्थले अर्थवत् इति पदस्योपादानाभावे ध अ न अ इति प्रत्येकम् अवयवस्यापि प्रातिपदिक संज्ञायाः प्राप्ति वर्तते, समुदायस्यापि प्रातिपदिक संज्ञायाः प्राप्ति अस्ति। तर्हि अधुना कस्य प्रातिपदिक संज्ञा स्यात्? तर्हि उच्यते समुदायस्यैव प्रातिपदिक संज्ञा स्यात् एकाच दुर्वचन न्यायेन। अतः अवयवानां प्रातिपदिक संज्ञा वारणार्थम् अर्थवत् इति पदं न अपेक्षते, तस्य वैयर्थ्यमेव इति महापूर्वपक्षेण पूर्वपक्षी अर्थवत् पदस्य वैयर्थ्यं प्रतिपादितम्। तत्र सिद्धान्तिभिः उच्यते यत् भवद्भिः प्रथमं किमुक्तं यत् अवयवानामपि प्रातिपदिक संज्ञायाः प्राप्ति वर्तते, समुदायस्यापि प्रातिपदिक संज्ञायाः प्राप्ति अस्ति। समुदायस्य प्रातिपदिक संज्ञा अंतरंगा वर्तते, अवयवस्य प्रातिपदिक संज्ञा अंतरंगा अस्ति, समुदायस्य प्रातिपदिक संज्ञा बहिरंगा वर्तते। अतः अंतरंगत्वात् अवयवानां प्रातिपदिक संज्ञां स्वीकृत्य तेभ्यः स्वाद्युत्पत्तिं च विधाय पश्चात् समुदायस्य प्रातिपदिक संज्ञा भविष्यति। अतः समुदायावयवत्वात् प्रत्येकं सुपः सुपो धातु प्रातिपदिकयोः इति सूत्रेण लुक् भविष्यति। तदर्थं प्रत्येकं वर्णानां प्रातिपदिक संज्ञायां सत्यां सुपः श्रवणापत्ति रूपः दोषः न वर्तते। अतः अर्थवत् इति पदं नोपादेयम् इति भवतां प्रथमः पूर्वपक्षः आसीत्। तत्र अस्तु आचार्य, हाँ एकः प्रश्नः अस्ति। हाँ हाँ अत्र वदन्तु। अवयवानां या प्रातिपदिकसंज्ञा सा अन्तरङ्गा अस्ति, समुदायस्य प्रातिपदिकसंज्ञा बहिरङ्गा, तर्हि अत्र असिद्धं बहिरङ्गम् अन्तरङ्गम् इति परिभाषायाः प्रवृत्तौ समुदायस्य प्रातिपदिकसंज्ञा तस्य असिद्धत्वं भवति। तेन समुदायात् तु सुबुत्पत्तिः न स्यात्, अर्थवत्वम् अपेक्षते इति आगतं खलु। अधुना वदामि। अधुना असिद्धं बहिरङ्गम् अन्तरङ्गे अस्याः परिभाषायाः अर्थः अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गम् असिद्धं भवति, अयमर्थः। अर्थात् यत्र अन्तरङ्गं कार्यं प्राप्तं बहिरङ्गं च कार्यं प्राप्तं तत्र अन्तरङ्गं कार्यम् एव बलवत् भवति बहिरङ्गस्य असिद्धत्वात्। एतावानेव अर्थः। अंतरंगे कार्ये क्रियमाणे पश्चात् बहिरंगम कार्यं न भवति, अयं तु न अर्थः। अधुना इयं परिभाषा यत्र अंतरंगमपि कार्यं प्राप्तं बहिरंगमपि कार्यं प्राप्तं तत्र बहिरंगापेक्षया अंतरंगस्य बलवत्वं बोध्यते। तर्हि अंतरंगम कार्यं बलवत्वात् प्रथमतया प्रवर्तते। अधुना अंतरंगम कार्यं यदि प्रवृत्तं तदा बहिरंगम कार्यं न प्रवर्तते इति तु परिभाषायाः नार्थः। असिद्धं बहिरंगम अंतरंगे, अंतरंगे कार्ये कर्तव्ये बहिरंगम असिद्धं भवति। यदा अंतरंगम कार्यं संपन्नं तदा तु बहिरंगस्य असिद्धत्व संपादनेन न किमपि प्रयोजनं, तदा तु बहिरंगम कार्यं भवत्येव, भवति न वा? आमामाम् भवत्येव। तर्हि अत्र अवयवानां प्रातिपदिक संज्ञा प्राप्ता वर्तते, समुदायस्यापि प्रातिपदिक संज्ञा प्राप्ता अस्ति। अवयवानां प्रातिपदिक संज्ञा अंतरंगा, समुदायस्य प्रातिपदिक संज्ञा बहिरंगा। तर्हि अत्र अंतरंगम कार्यं स्यात् प्रथमतया बहिरंगम वा इत्याकांक्षायाम् असिद्धं बहिरंगम अंतरंगे इयं परिभाषा उपतिष्ठते। एवञ्च
अवयवानाम् अंतरंगे प्रातिपदिक संज्ञा रूपे कार्ये कर्तव्ये बहिरंगस्य समुदायस्य असिद्धत्वं बोध्यते। तदानीं समुदायः अस्त्येव न, तर्हि अंतरंगत्वात् अवयवानां प्रातिपदिक संज्ञा जाता। यदि अंतरंगं सुसंपन्नं तदा बहिरंगस्य असिद्धत्व बोधनस्य प्रयोजनं न भवति। अतः समुदायस्य यद्यपि प्रातिपदिक संज्ञा बहिरंगा तथापि अंतरंग कार्य संपादनानंतरं बहिरंगं कार्यं तु भवत्येव। अतः समुदायस्यापि प्रातिपदिक संज्ञा भविष्यति। अधुना प्रातिपदिका व्यवत्वं प्रत्येकं वर्णेभ्यः उत्पन्ने स्वादि प्रत्यये सुलभम्। अतः सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपः लुग् भविष्यति। सुपः श्रवणापत्ति रूपः दोषः नास्ति इति प्रथम पूर्व पक्ष निरूपणावसरे भवद्भिः प्रतिपादितमासीत्। अस्तु, सुपः श्रवणापत्ति रूपः दोषः नास्ति, तथापि न इत्यस्य प्रातिपदिकत्वात् पदत्वाच्च धन घटक न इत्यस्य बल घटक न इत्यस्य प्रातिपदिकत्वात् पदत्वाच्च न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्ति स्यात्। अतः आवश्यमेव प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा वारणीया। तदर्थम् अर्थवत् इति पदं सूत्रे अपेक्षत एव। आचार्य, इदानीं मम मनसि एका शङ्का वर्तते। अन्तरङ्गत्वात् अवयवेभ्यः सुबुत्पत्तिः क्रियते, तदा समुदायस्य प्रातिपदिकसंज्ञा वक्तुं नैव शक्यते, यतोहि समासग्रहणकृतनियमेन तस्य व्यावृत्तिः भविष्यति। यतोहि तद् वाक्यवत् अनेकेषां पदानां समुदायः स वर्तते। तर्हि भवताम् आशयः अवगतः। इदानीं समास ग्रहण कृत नियमेन व्यावृत्ति स्यात्, समुदायस्य प्रातिपदिक संज्ञा न स्यात् इति भवताम् आशयः। यतोहि यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव तेन वाक्यस्य न। तथा च अत्र धन सु ध सु न सु अ सु एवं अस्ति चेत् ध इत्यस्यापि पदत्वम्, अ इत्यस्यापि पदत्वम्, न इत्यस्यापि पदत्वम्, अ इत्यस्यापि पदत्वम्। एवञ्च सुबन्त समुदाय रूपम् इदं वाक्यं जातम्। अस्मिन् वाक्ये पूर्व भागः पदमस्ति, अत्र च समासः न वर्तते इति कृत्वा समास ग्रहण कृत नियमेन व्यावृत्तिः भविष्यति। अतः समुदायस्य प्रातिपदिक संज्ञायाः अभावात् प्रातिपदिकाव्यवत्वात् सुपः लुक् कर्तुं न शक्यते इति भवताम् आशयः खलु मयंक जी? न श्रूयते भवताम्? अयमेव आशयः खलु? अस्तु, मन्ये अयमेव आशयः वर्तते। किंतु समास ग्रहण कृत नियमेन व्यावृत्तिः वक्तुं न शक्यते, यतोहि भवतां शब्दाः न श्रूयन्ते। आशयः मया अवगतः, किंतु भवताम् आशयम् अहम् अनुदितवान्। तस्य समाधानम् उच्यते यत् समास ग्रहण कृत नियमेन व्यावृत्तिः वक्तुं न शक्यते, यतोहि अधुना अर्थवत् संघातानां समास ग्रहणं नियमार्थम्, एवञ्च अर्थवतां समुदायः अर्थवत् समुदायः
अर्थवांश्चासौ समुदायः अर्थवत् समुदायः। तर्हि अत्र धनसु धसु असु न सु असु इति यः समुदायः वर्तते स समुदायः अर्थवतां समुदायः न वर्तते। अयं समुदायः अर्थवान् सन्नपि अर्थवतां समुदायः नास्ति। अतएव समास ग्रहण कृत नियमेन अस्य न व्यावृत्तिः इति भाष्यमते। अन्याचार्याणां भट्टोजीदीक्षितानां शब्दरत्नकाराणां नागेशभट्टानां दिशा विचार्यते चेत् स्वातंत्र्येण प्रयोगार्ह अर्थवत् पूर्वावयवकः स्वातंत्र्येण प्रयोगार्ह अर्थवत् उत्तरावयवकः यह समुदायः तस्य चेत् तर्हि समासस्यैव इति नियमस्वरूपं वर्तते। एवञ्च ध सु अ सु न सु अ सु अयं समुदायः अर्थवत् पूर्वावयवकः अर्थवत् उत्तरावयवकः न वर्तते इति कृत्वा नियमकुक्षौ तस्य न प्रवेशः। अतएव समास ग्रहण कृत नियमेन व्यावृत्तिः न संभवति। तस्मात् पूर्वपक्षिणान्वये समुदायस्य प्रातिपदिक संज्ञा स्यादेव प्रातिपदिकावयवत्वात् सुपः लुक्च स्यात्। अतः सुपः श्रवणापत्ति रूपः दोषः न वर्तते। दोषः कः? न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपः। यतोहि न इति प्रातिपदिकम् आसीत् अर्थवत् पदस्य ग्रहणाभावे। एवञ्च न इत्यस्मात् शब्दात् वर्णात् सुप्रत्ययः जातः तस्य सुपो धातु प्रातिपदिकयोः इति सूत्रेण लुक् अपि कृतः। एवञ्च न इति पद संज्ञकम् अपि अस्ति प्रातिपदिक संज्ञकम् अपि अस्ति। एवञ्च प्रातिपदिक संज्ञकं यत् पदं न इति तदन्तस्य लोपः स्यात् तर्हि व्यपदेशिवद् भावेन अत्र तदन्तं भवति न इति तस्य न लोपः प्रातिपदिकान्तस्य इति सूत्रेण न लोपापत्ति स्यात्। तद्वारणार्थम् अर्थवद् इति पदं सूत्रे उपादेयं वर्तते। द्वितीयः दोषः भवद्भिः दत्तः यत् एकाच द्विर्वचन न्यायेन अत्र समुदायस्यैव प्रातिपदिक संज्ञा स्यात् प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा न स्यात् इति द्वितीयस्मिन् कल्पे भवद्भिः पूर्वपक्षः कृतः। तत्र सिद्धान्तिभिः उच्यते यत् भूब ल भूब अ इत्यत्र एकाच द्विर्वचन न्यायस्य प्रवृत्तिः भवितुमर्हति। यतोहि कथं तत्र समुदाये दुरुच्यमाने अवयवाः अपि दुरुक्ताः भवति। किन्तु अतः दृष्टान्ते तु वक्तुं शक्यते बभूव इत्यत्र भूव इत्यस्य द्वित्वे कृते तद घटकस्य प्रत्येकं वर्णस्य द्वित्वं भवति। किन्तु अत्र दार्ष्टान्ते ध अ न अ इति समुदायस्य प्रातिपदिक संज्ञायां प्रत्येकं वर्णस्य प्रातिपदिक संज्ञा भवति इति भवतां पूर्वपक्षिणामपि न अभिप्रेतम्। अतः दृष्टान्त दार्ष्टान्तयोः वैषम्यम् आगतम्। तस्मात् एकाच दुर्वचन न्यायेन अत्र वृक्ष प्रचलन न्यायेन वा अत्र समुदायस्यैव प्रातिपदिक संज्ञा इति वक्तुं न शक्यते। यतोहि वृक्ष प्रचलन न्यायस्य कुत्र विषयता भवति, एकाच दुर्वचन न्यायस्य कुत्र विषयता भवति? यत्र समुदायस्य कार्ये क्रियमाणे तत्कार्यं प्रत्येकम् अवयवस्यापि प्राप्तं भवति तदा समुदायस्यैव कार्यं क्रियते। यथा द्वित्वं भूब इति समुदायस्य द्वित्वे कृते
भुव इत्यस्य यावन्तः वर्णाः अवयवाः वर्तन्ते तेषां सर्वेषामपि द्वित्वं भवति। भुव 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 इत्यस्य द्वित्वे कृते स्थितिः कथं भवति? भुव भुव अ। अधुना पश्यन्तु, अत्र भकारस्य द्वित्वं जातम्, उकारस्य द्वित्वं जातम्, बकारस्य द्वित्वं जातम्। एवञ्च भुव इति समुदायस्य द्वित्वे कृते सति भुव घटक प्रत्येकम् अवयवस्यापि द्वित्वं जातम् इति कृत्वा अत्र एकाच दुर्वचन न्यायेन समुदायस्य द्वित्वं कर्तुं शक्यते। किन्तु अत्र धन ध अ न अ इत्यत्र समुदायस्य प्रातिपदिक संज्ञायां प्रत्येकं वर्णस्य प्रातिपदिक संज्ञायाः लाभो न भवति। अतः अत्र एकाच दुर्वचन न्यायस्य विषयता न वर्तते। उत्तम जी। आम् महोदय, आम्। एकाच दुर्वचन न्यायस्य तत्रैव विषयता भवति यत्र समुदायस्य कार्ये क्रियमाणे सति तत्कार्यं प्रत्येकम् अवयवस्यापि प्राप्तं भवति। आम्। तत्रैव एकाच दुर्वचन न्यायस्य प्रवृत्तिः। यथा द्वित्वस्थले भुव इति समुदायस्य द्वित्वे कृते भुव इत्यत्र कति अवयवाः वर्तन्ते? त्रयः। भू भ उ भू भुब् उब्। किञ्चित् तिष्ठन्तु। हाँ भ उ ब। हाँ, तर्हि कति अवयवाः सन्ति? त्रयः। तर्हि भुव इत्यस्य द्वित्वे कृते त्रयाणामपि अवयवानां द्वित्वं भवति न वा? भवति आम् महोदय। भवति। अतः अत्र एकाच दुर्वचन न्यायेन समुदायस्य द्वित्वरूपं कार्यं कर्तुं शक्यते। किन्तु ध अ न अ इत्यत्र समुदायस्य प्रातिपदिक संज्ञायां प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा न भवति। अतः अत्र एकाच दुर्वचन न्यायस्य विषयता न वर्तते। एवमेव वृक्ष प्रचलन न्यायस्यापि न विषयता। यतोहि वृक्षे प्रचाल्यमाने सति तत्पत्राणि तद अवयवाश्च प्रचलिताः भवन्ति। अत्र वृक्ष स्थानापन्नः वर्तते समुदायः, प्रचाल्यमान स्थानापन्ना वर्तते प्रातिपदिक संज्ञा। तर्हि समुदाय वृक्ष स्थानापन्नस्य समुदायस्य प्रचाल्यमान स्थानापन्न प्रातिपदिक संज्ञायां कृतायां अवयव स्थानापन्न शाखा स्थानापन्न प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञायाः लाभो न भवति। अतः अत्र वृक्ष प्रचलन न्यायस्य प्रवृत्तिः न वर्तते। यदि भवद्भिः उच्यते लाभः भवति तदा अस्मदिष्ट सिद्धिः। मयापि तदेव प्रतिपाद्यते यत् प्रत्येकम् अवयवस्यापि प्रातिपदिक संज्ञा स्यात्। भवद्भिः अपि प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा स्वीकृता एव। तर्हि भवतां पूर्वपक्षीणाम् अस्मन्मते प्रवेशापत्तिः। अतः अत्र वृक्ष प्रचलन न्यायेन एकाच दुर्वचन न्यायेन वा समुदायस्य प्रातिपदिक संज्ञायाः आपत्तिः। समुदायस्यैव प्रातिपदिक संज्ञा स्यात्, प्रत्येकम् अवयवानां प्रातिपदिक संज्ञायाः आपत्तिः वारयितुं न शक्यते। तदर्थम् अर्थवत् इति पदं सूत्रे उपादेयम् अस्ति इति सिद्धान्तिना उक्तम्। तदुपरि पूर्वपक्षी कथयति यत् सत्यं। महोदय, हाँ, धन इति समुदाय कथं तद् अवयवानां प्रातिपदिक संज्ञा न भवति? यतोहि अधुना ध अ न अ इति समुदायस्यैव खलु प्रातिपदिक संज्ञा भवति। प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा न भवति। यदि प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा स्यात् तर्हि या संज्ञा सा फलवती। आम्। तस्य किंचित फलं न दृश्यते, प्रातिपदिक संज्ञायाः फलं न दृश्यते। अतः प्रातिपदिक संज्ञायाः अभावः अस्माभिः ज्ञायते। यत्र समुदायस्य
प्रातिपदिक संज्ञा भवति तत्र तद अवयवस्य प्रातिपदिक संज्ञा न भवति। अर्थवत् पदसत्वे अनर्थकत्वात्। अर्थवत् पदाभावे तु प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञायाः आपत्तिः दातव्या एव अस्ति। सैकत जी? आम् महोदय। राम इत्यत्र प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा न भवति। किमर्थं प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा न भवति? यदा अर्थवत् सूत्रे अर्थवत् इति पदम् अस्ति तदा राम इति समुदायः अर्थवान् अस्ति, प्रत्येकम् अवयवः वा? समुदायः। अतः अवयवः अर्थवान् नास्ति, अतः प्रत्येकम् अवयवानाम् अर्थवत्वाभावात् न प्रातिपदिक संज्ञा। यदा तु अर्थवत् इति पदं नास्ति तदानीं पृच्छ्यते यत् प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा कथं न भवति? तर्हि प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा न भवति इदानीं स्यात् इत्येव आपादनम् अस्ति, दोषः वर्तते। अतः अर्थवत् इति पदस्य अभावे प्रत्येकं वर्णस्य प्रातिपदिक संज्ञा स्यादेव। तस्य वारणार्थम् अर्थवत् सूत्रे अर्थवत् इति पदम् आवश्यकम्। अधुना पूर्व पक्षी कथयति यत् भवद्भिः अर्थवत् पदस्य प्रयोजनं प्रतिपादितं यत् अनर्थक वर्णानां प्रातिपदिक संज्ञा व्यावृत्त्यर्थं सूत्रे अर्थवत् इति पदस्य उपादानं कर्तव्यम्। किन्तु अर्थवत् इति पदस्योपादानाभावेपि अनर्थकस्य वर्णस्य प्रातिपदिक संज्ञायाः व्यावृत्तिः कर्तुं शक्यते। यतोहि एका परिभाषा वर्तते अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्। यत्र अर्थवतः अनर्थकस्य च कार्यं प्राप्तं तत्र अर्थवत एव कार्यं भवति, अनर्थकस्य कार्यं न भवति इति पूर्वपक्षी कथयति। एवञ्च अर्थवत् पदस्य अभावे धनं वनम् इत्यादौ अनर्थकस्य प्रत्येकम् अवयवस्य प्रातिपदिक संज्ञा प्राप्ता। एवञ्च अर्थवतः धन इति समुदायस्यापि प्रातिपदिक संज्ञा प्राप्ता। तत्र अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इत्यनया परिभाषया अर्थवतः समुदायस्यैव प्रातिपदिक संज्ञा भविष्यति, अनर्थकस्य समुदायस्य प्रातिपदिक संज्ञा न भवति। तस्मात् अर्थवत् परिभाषयैव अनर्थकस्य प्रातिपदिक संज्ञा व्यावृत्ति सिद्धे तस्य अनर्थकस्य प्रातिपदिक संज्ञा व्यावृत्त्यर्थम् अर्थवत् सूत्रे अर्थवत् पदस्योपादानं नावश्यकम् इति पूर्वपक्षी कथयति। तस्य समाधानं सिद्धान्ती वदति सत्यम्। अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अनया परिभाषया अनर्थकस्य व्यावृत्तिः कर्तुं शक्यते, किन्तु पूर्वम् इदं संप्रधार्यताम् यत् अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इयं परिभाषा कुत्र प्रवर्तते कुत्रचन। यतोहि सर्वत्र यत्र अर्थवतः अनर्थकस्य च कार्यं भवति तत्र अर्थवत एव कार्यं स्यात्। एतादृशार्थकरणे महदनिष्टं स्यात्। अधुना शुद्ध्युपास्य इत्यत्र इको यणचि इति सूत्रेण यणादेशः भवति। इकपद बोध्यः इकारः अर्थवान् अपि संभवति अनर्थकः अपि संभवति। यथा इश्च अश्च इति इत्यनयोः समाहारः यम् तस्य यस्य यस्येति च। यस्य इति पदस्य विग्रह कथं क्रियते? इश्च अश्च इति यम् तस्य यस्य।
तर्हि अत्र इकारः अर्थवान् अस्ति, तस्य स्थाने यणादेशः इको यणचि इति सूत्रेण क्रियते। एवञ्च यत्र इकारः अर्थवान् अस्ति तस्यैव स्थाने यणादेशस्य अनर्थकस्य सुधि शब्दावयव धकारोत्तरवर्ती इकारस्य स्थाने यणादेशः एव न स्यात्। तथा च अनिष्टं रूपं प्रसज्येत इष्टं च न सिद्धेत्। अतः इदं वक्तव्यं यत् अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इयं परिभाषा कुत्र प्रवर्तते कुत्र च न। तर्हि पूर्व पक्षी पृच्छति भवद्भिरेव वक्तव्यं कुत्र प्रवर्तते कुत्र च न। तदा सिद्धान्ती वदति यत्र विशिष्ट रूपोपादानं तत्रैव अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इयं परिभाषा प्रवर्तते। विशिष्ट रूपोपादानत्वं नाम आनुपूर्व्यवच्छिन्न विषयता प्रयोजकत्वं विशिष्ट रूपोपादानत्वम्। आनुपूर्व्यवच्छिन्न विषयता प्रयोजकत्वम् इत्यस्य कः अभिप्रायः? तर्हि सूत्रे वार्तिके वा यस्याः आनुपूर्व्याः उपदेशः वर्तते तादृशी एव आनुपूर्वी यदि लक्ष्येऽपि लभ्यते तदा सूत्रे वार्तिके वा विशिष्ट रूपोपादानम् अस्ति, तत् विशिष्ट रूपोपादानम् अस्ति इति उच्यते। आनुपूर्व्यवच्छिन्न विषयता प्रयोजकत्वं विशिष्ट रूपोपादानत्वं। तस्य अयमेव सरलार्थः। यादृशी आनुपूर्वी सूत्रे वार्तिके वा लभ्यते तादृशी एव आनुपूर्वी यदि लक्ष्येऽपि लभ्यते तदा सूत्रे तत् विशिष्ट रूपोपादानं भवति वार्तिके वा। यथा पश्यन्तु प्रादुहोढोढ्येषु अत्र ऊढ इत्यत्र या आनुपूर्वी पठिता वर्तते प्रौढ ऊढ इत्यवस्थायां ऊढ इत्यत्र सा एव आनुपूर्वी लभ्यते न वा? लभ्यते एव। अतः प्रादुहोढोढ्येषु इति वार्तिके ऊढ शब्दे यादृशानुपूर्वी पठिता वर्तते तादृशा एव आनुपूर्वी लक्ष्येऽपि लभ्यते। अतः ऊढ इति विशिष्ट रूपोपादानम् अस्ति। एवञ्च अत्र अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिर्भवति। तथा च अर्थवती अर्थवत् ऊढ शब्द घटक उकार रूप अचिपरतः कस्मात् प्रशब्दावयव अकारात् प्रादुहोढोढ्येषु इति वार्तिकस्य अर्थः भवति प्रशब्दावयव अकारात् अर्थवत् ऊढ शब्दावयव उकार रूप अचिपरतः पूर्वपरयोः स्थाने वृद्धि एकादेशः भवति। तर्हि प्रौढः इत्यत्र प्रशब्दावयव अकारात् अर्थवान् ऊढ शब्दः अस्ति, तद अवयवः उकारः अच वर्तते, तस्मिन् परतः प्रादुहोढोढ्येषु इति वार्तिकेन पूर्वपरयोः स्थाने वृद्धि आदेशः भवति। तेन प्रौढः प्रौढी इति रूपं सिद्ध्यति। किन्तु प्रोढवान् प्रऊढवान् इत्यत्र प्रशब्दावयव अवर्णा अकारात् अर्थवत् ऊढ शब्दः न वर्तते। तत्र ऊढ शब्दः नास्ति। ऊढवान् अयमेव शब्दः अर्थवान् अस्ति, तस्य एकदेशः ऊढ शब्दः अनर्थकः वर्तते। एवञ्च अत्र अर्थवत् ऊढ शब्दावयव उकार रूप अचः अभावात् प्रोढवान् इत्यत्र वृद्धि न भवति। तर्हि यत्र विशिष्ट रूपोपादानम् अस्ति भवति
तत्रैव अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इयं परिभाषा प्रवर्तते। अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इत्यत्र तु विशिष्ट रूपोपादानं न वर्तते। अर्थवत् इति पदमपि विशिष्ट रूपोपादानं नास्ति। अधातुः इत्यपि विशिष्ट रूपोपादानं न वर्तते, यतो हि अधातु इति पदम् अ ध आ त उ इति आनुपूर्व्याः बोधकं न भवति। अप्रत्यय इति पदम् अ प र अ त य अ य अ इत्यस्याः आनुपूर्व्याः बोधकं न भवति। प्रातिपदिकम् इति पदमपि प्रातिपदिक इत्यस्याः आनुपूर्व्याः बोधकं न भवति। एवञ्च विशिष्ट रूपोपादानस्य अर्थवत् सूत्रे अभावात् अत्र अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिर्न भवति। यथा इको यणचि इति सूत्रे कस्यचित् विशिष्ट रूपोपादानस्य अभावात् इको यणचि इति सूत्रे अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः न प्रवृत्तिः, तद्वत् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेपि विशिष्ट रूपोपादानस्य अभावात् अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिर्भवितुं नार्हति। अतः अनर्थकस्य प्रातिपदिक संज्ञायाः व्यावृत्ति न सिद्धा। तदर्थम् अर्थवत् इति सूत्रे अर्थवत् इति पदम् आवश्यकमेव। अर्थवत् इति पदस्य उपादानाभावे अनर्थकस्य वर्णस्य व्यावृत्तिः प्रातिपदिक संज्ञायाः व्यावृत्तिः कर्तुं न शक्यते। तस्मात् अर्थवत् इति पदम् आवश्यकमेव अस्ति इति सिद्धान्तिना उच्यते। अत्रैव विरमामि। इतः परं यदि छात्राणां जिज्ञासा वर्तते केषाञ्चित् विदुषां वा तर्हि कृपया वदन्तु। आचार्य प्रणव। हाँ, प्रणामः प्रणामः, वदन्तु। पूर्वम् अद्य वर्गे यत् पाठितं तत्र पूर्वभागे भवता उक्तम् अर्थसन्निहिते च इति सूत्रेण अर्थस्य स्थिति विग्रहे अर्थिति स्यात् कथं न, तत्र अर्थशब्दः धनवाचकः गृहीतः। मम प्रश्नः अर्थशब्दः अदन्तं वर्तते, तर्हि हाँ, अर्थइनि ठनौ इति सूत्रेण इनि प्रत्ययो वा ठन् प्रत्ययो वा स्यात् खलु? एवं हाँ वक्तुं शक्यते, किन्तु हाँ किन्तु अधुना अर्थी आर्थिक इत्यादि शब्दाः कदा अविधेयवाचक अर्थ शब्दात् अत इन ठनौ अर्थात् च सन्निहिते वा इत्याभ्यां शास्त्राभ्याम् इनि प्रत्ययः न भवति। शब्दः अर्थी इति नैव व्यवहारः। शब्दः अर्थवान् अयमेव व्यवहारः। इत्युक्ते किम् अवगतम् यत् अविधेयवाचक अर्थ शब्दात् मतु प्रत्यय एव भवति। अविधेयवाचक अर्थ शब्दात् इन प्रत्ययः ठन् प्रत्ययो वा न भवति। एवं शब्दः अर्थी इति व्यवहारे क्वचित् भवद्भिः श्रुतं वर्तते, न श्रुतं? न न न न, परन्तु अदन्तम् आसीत् इति कृत्वा मया पृष्टं यद् न सत्यं, साधु साधु प्रश्नः प्रश्नः साधु। तर्हि तत् भवद्भिः अवगन्तव्यं यत् अविधेय सर्वत्रैव अर्थशब्दः अविधेयवाच्यः वाचकः एव गृह्यते। अत एव प्रत्यय पर्युदासः सार्थकः इत्युक्तं खलु। एवं यदा अर्थशब्दः अविधेयवाचकः गृह्यते तदा अर्थवत्वं नाम वृत्तिमत्वं,
तत्र वृत्तिमत्व रूपार्थवत्व स्वीकारे किं प्रमाणम? तर्हि धातु पर्युदासः प्रत्यय पर्युदास एव प्रमाणम। यतो हि धातु प्रत्यययोः वृत्तिमत्व रूपार्थवत्वापेक्षया अन्यत् किमपि अर्थवत्वं न भवति। धातौ प्रत्यये वा गावः तिष्ठन्ति, हिरण्यं वर्तते, भवनानि सन्ति, तर्हि यदि न सन्ति चेत् धातवः अर्थवन्ताः, धातवः अर्थवन्तः, प्रत्ययाः अर्थवन्तः इत्युक्ते धातौ प्रत्यये च कीदृशम् अर्थवत्वम् अस्ति? वृत्तिमत्व रूपम् अर्थवत्वमेव। तस्य वृत्तिमत्व रूपार्थवत्वस्य अर्थवत् शब्देन लाभः अविधेयवाचक अर्थ शब्द ग्रहणे एव संभवति। धनवाचक, प्रयोजनवाचक, निवृत्तिवाचक अर्थ शब्दस्य ग्रहणे तु वृत्तिमत्व रूपार्थवत्वस्य लाभः न संभवति। एवं महोदय, स्पष्टम्। अन्येषाम्? अस्तु चेत् अत्रैव समापयामि। आदिशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपराम्। अस्मद्विद्यागुरूणां स्वकीयां वाक्य पुष्पाञ्जलिं विनिवेद्य विदुषश्च प्रणम्य अत्रैव विरमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते